ओम श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते ञङ् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र वयं सर्वादौ तावत् सूचिसूत्रिमूत्र्यत्यर्च्यशूर्णोतिभ्यो यं वाच्यः इति अस्य वार्तिकस्य यानि उदाहरणानि भवन्ति तानि उदाहरणानि पठितवन्तः। तत्रापि गते पाठे विशिष्य तत्र अस्मिन् वार्तिके ये अजादयः धातवः वर्तन्ते तान् धातून् आदाय एव चर्चा प्रवृत्ता। तत्र अटधातोः सन्दर्भे तावत् दीर्घो कितः इति अकितः अभ्यासस्य दीर्घः स्यात् ञङि ञङ् लुकि च इति सूत्रं तत्र पठितम्। अस्य अटाट्यते नाम अभ्यासस्य दीर्घः अत्र एतेन उक्तः। अटाट्यते इत्यादीनि रूपाणि तत्र साधितानि इति तत्र उक्तम्। ततश्च ञङि च इत्यत्र अर्थः पठितः। अर्तेः नाम ऋगतौ इति धातोः विषये इदं सूत्रं पठितम्। अस्य सूत्रस्य अर्थः च दृष्टः। अर्तेः संयोगादेश्च ऋतः नाम अर्तिः धातुः नाम ऋगतौ इति धातुः तादृशः ऋकारान्तश्च यः धातुः यः संयोगादिः भवति गुणः स्यात् ञङि ञङ् लुकि च अरारिता इति रूपं साधितम्। ततः अश् धातोः अशासित, ततः तत्र ऊर्णूय धातोः ऊर्णोनूयते इति रूपं पठितम्। भितिर्विदारण इति धातोः बेभिद्यते इत्यत्र उक्तं। बेभिद्य इत्येतस्य लुडादिषु विशेषः उक्तः। अल्लोपस्य स्थानिवत्वान्नोपधागुणः बेभिदित इति तत्र साधितं। ततः नित्यं कौटिल्ये गतौ इति अग्रे सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः। गत्यर्थात् कौटिल्ये एव यं स्यात् न तु क्रियासमभिहारे इति सूत्रस्य अर्थः दृष्टः। कुटिलं व्रजति वा व्रज्यते इति तत्र उदाहृतम्। ततः लूपसादाचारा जापा जाभा दाह दाश ऋभ्यो भावग्रहायाम् इति सूत्रस्य अर्थः च पठितः। एभ्यः धात्वर्थग्रहायामेव नाम एभ्यः लुपादयः ये वर्तन्ते सूत्रे ये पठिताः तेभ्यः अपि च किमुक्तम् एभ्यः धात्वर्थग्रहायामेव यं स्यात् इति सूत्रार्थः दृष्टः। गर्हितं लुम्पति लोलुप्यते लुपविमोहने
इत्यत्र धातुः इति अत्र धातुः भवति। अस्य रूपाणि तु अस्माभिः पठनीयानि सन्ति। एतावान् विशेषः गते पाठे मूले विचारितः। व्याख्यायाः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। गत्यर्थात् कौटिल्य एव इति। गत्यर्थवृत्तेर्धातोः कौटिल्ये द्योत्ये एव यङित्यर्थः। एव शब्दव्यवच्छेद्यमाः न तु क्रियासमभिहारे इति। लघुशब्देन्दुशेखरे तु गत्यर्थेभ्यः क्रियासमभिहारे यङस्त्येवेति प्रपञ्चितम्। लूपसादा लूपसादा चारा जापा जाभः दाः दश गृ एषां द्वन्द्वः यङित्यनुवर्तते। भावो धात्वर्थः तद्गता गर्ह भावगर्ह। नित्यम् इत्यनुवृत्तम् एवकारार्थम् तदाह एभ्य इत्यादि इति एतावत् पर्यन्तः च व्याख्यायाः भागः गते पाठे पठितोऽभूत्। अयम् अस्मत्क्रमे यङ् प्रकरणस्य द्वितीयः पाठः प्रवृत्तः। अधुना तावत् अस्मत्क्रमे यङ् प्रकरणस्यास्य तृतीयः पाठः तत्र आरब्धो भवति। तत्र लोलुप्य इति यङन्तः योऽयं धातुः गते पाठे सज्जीकृतः साधितः तदीयानि रूपाणि कथयामः। तत्र लटि लोलुप्यते लोलुप्येते लोलुप्यन्ते लोलुप्यसे लोलुप्येथे लोलुप्यध्वे लोलुप्ये लोलुप्यावहे लोलुप्यामहे। लिटि लोलुप्याञ्चक्रे लोलुप्याञ्चक्राते लोलुप्याञ्चक्रिरे लोलुप्याञ्चक्रिषे लोलुप्याञ्चक्राथे लोलुप्याञ्चक्रिड्वे लोलुप्याञ्चक्रे लोलुप्याञ्चक्रिवहे लोलुप्याञ्चक्रिमहे। भुवि लिटि लोलुपां बभूव लोलुपां बभूविव लोलुपां बभूविम लोलुपां बभूविथ लोलुपां बभूवथुः लोलुपां मैं मध्यमपुरुषः सम्यक् नोक्तः पुनः वदामि। लोलुपां बभूव लोलुपां बभूवतुः लोलुपां बभूवुः लोलुपां बभूविथ लोलुपां बभूवतुः लोलुपां बभूव लोलुपां बभूव लोलुपां बभूविव लोलुपां बभूविम। असिलिटि लोलुपामास लोलुपामासतुः लोलुपामासुः लोलुपामासिथ लोलुपामासथुः लोलुपामास लोलुपामास लोलुपामासिव लोलुपामासिम। लुटि लोलुपिता लोलुपितारौ लोलुपितारः लोलुपितासे लोलुपितासाथे लोलुपिताध्वे लोलुपिताहे लोलुपितास्वहे लोलुपितास्महे। यस्य हलः इत्यस्य अत्र प्रवृत्तिः रोरुचाञ्चक्रे रोरुचिता इत्यादिवत् द्रष्टव्या। लृट् लकारे लोलुपिष्यते लोलुपिष्येते लोलुपिष्यन्ते लोलुपिष्यसे लोलुपिष्येथे लोलुपिष्यध्वे लोलुपिष्ये लोलुपिष्यावहे लोलुपिष्यामहे। लोटि लोलुप्यतां लोलुप्येतां लोलुप्यन्तां लोलुप्यस्व लोलुप्येधां लोलुप्यध्वं लोलुप्यै लोलुप्यावहै लोलुप्यामहै। लङि अलोलुप्यता अलोलुप्येताम् अलोलुप्यन्ता अलोलुप्यथाः अलोलुप्येधाम् अलोलुप्यध्वम् अलोलुप्ये अलोलुप्यावहि अलोलुप्यामहि। विधिलिङि लोलुप्येता लोलुप्येयातां लोलुप्येरन् लोलुप्येथाः लोलुप्येयाथां लोलुप्येध्वम् लोलुप्येया लोलुप्येवहि लोलुप्येमहि। ततः आशीर्लिङि
लोलुपिशीष्ट लोलुपिशीयास्तां लोलुपिशीरन् लोलुपिशीष्ठाः लोलुपिशीयास्थां लोलुपिशीढ्वं लोलुपिशीय लोलुपिशीवहि लोलुपिशीमहि। ततः लुङि अलोलुपिष्टा अलोलुपिषाताम् अलोलुपिषता अलोलुपिष्ठाः अलोलुपिषाथाम् अलोलुपिढ्वम् अलोलुपिषि अलोलुपिष्वहि अलोलुपिष्महि। लृङि अलोलुपिष्यता अलोलुपिष्येताम् अलोलुपिष्यन्त अलोलुपिष्यथाः अलोलुपिष्येथाम् अलोलुपिष्यध्वम् अलोलुपिष्ये अलोलुपिष्यावहि अलोलुपिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। भावगर्हायाम् एव यङ् भवति इति अस्मिन् क्रमे द्वितीयः धातुः सद इति भवति। तस्य मूले सासद्यते इति रूपं प्रदत्तं दृश्यते। किमपि नास्ति, सद य अर्थात् यङ् सद य सा सद य दीर्घोकितः। सम्यक्। लुप अथवा भू इत्यादि धातु संदर्भे तु दीर्घोकितः न भवति। तत्र गुणो यङ् लुकोः इत्येव भवति। प्रकृते तु गुणस्य अवसरः नास्ति सद इत्यत्र, यतोहि इको गुणवृद्धिः इति परिभाषायाः उपस्थित्या प्रकृते इक एव न लभ्यते। अस्तु, सासद्या इति यङन्तः धातुः अत्र सम्पद्यते। अस्य लटि सासद्यते सासद्येते सासद्यन्ते सासद्यसे सासद्येथे सासद्यध्वे सासद्ये सासद्यावहे सासद्यामहे। लिटि सासदाञ्चक्रे सासदाञ्चक्राते सासदाञ्चक्रिरे सासदाञ्चक्रिषे सासदाञ्चक्राथे सासदाञ्चक्रिड्वे सासदाञ्चक्रे सासदाञ्चक्रिवहे सासदाञ्चक्रिमहे। ततः भुविलिटि सासदां बभूव सासदां बभूवतुः सासदां बभूवुः सासदां बभूविथ सासदां बभूवत्थुः सासदां बभूव सासदां बभूव सासदां बभूविव सासदां बभूविम। असिलिटि सासदामास सासदामासतुः सासदामासुः सासदामासिथ सासदामासथुः सासदामास सासदामास सासदामासिव सासदामासिम। ततः लुटि सासदिता सासदितारौ सासदितारः सासदितासे सासदितासाथे सासदिताध्वे सासदिताहे सासदितास्वहे सासदितास्महे। लृटि सासदिष्यते सासदिष्येते सासदिष्यन्ते सासदिष्यसे सासदिष्येथे सासदिष्यध्वे सासदिष्ये सासदिष्यावहे सासदिष्यामहे। लोटि सासद्यतां सासद्येतां सासद्यन्तां सासद्यस्व सासद्येथां सासद्यध्वं सासद्यै सासद्यावहै सासद्यामहै। लङि असासद्यता असासद्येताम् असासद्यन्त असासद्यथाः असासद्येथाम् असासद्यध्वम् असासद्ये असासद्यावहि असासद्यामहि। विधिलिङि सासद्येता सासद्येयातां सासद्येरन् सासद्येथाः सासद्येयाथां सासद्येध्वम् सासद्येय सासद्येवहि सासद्येमहि। आशिलिङि सासदिशीष्ट सासदिशीयास्तां सासदिशीरन् सासदिशीष्ठाः सासदिशीयास्थां सासदिशीढ्वम् सासदिशीय सासदिशीवहि सासदिशीमहि। लुङि असासदिष्ट असासदिशाताम् असासदिशता असासदिष्ठाः असासदिशाथाम् असासदिढ्वम्
असासदिषि असासदिष्वहि असासदिष्महि लृङि असासदिष्यता असासदिष्येतान् असासदिष्यन्त असासदिष्यथाः असासदिष्येथान् असासदिष्यध्वम् असासदिष्ये असासदिष्यावहि असासदिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः लुपसदचर इति सूत्रे अग्रे चर इति धातुः भवति। अत्र चर तदेव कत्यर्थकः भवति खलु चरगतिभक्षणयोः। चर इति धातोः तत्र यङ् भवति, द्वित्वं भवति। यङः अपि पूर्वं तत्र कश्चन विशेषः उच्यते। नाम द्वित्वात् पूर्वं यङ् तु आदौ अपेक्षितः, नाम अग्रिमविशेषाय यङ् तु आदौ अपेक्षितः। सूत्रं पठ्यते चरफलोश्च इति। तत्र चरफलोः द्वितीयाविभक्तेः षष्ठीविभक्तेः द्विवचनान्तम् इदं भवति। च इति अव्ययं भवति। चरश्च फल्च चरफलौ तयोः चरफलोः इतरेतरयोगद्वन्द्वः भवति। चर इत्यत्र रेफोत्रवर्ती अकारः उच्चारणार्थः, फल इत्यत्र तु नाश्रितः सः अकारः। व्याख्याता कथयति, साप्तमिकमस्ति खलु इदं सूत्रम्, अतः व्याख्याता कथयति अत्र लोपोऽभ्यासस्य इत्यस्मात् अभ्यासस्य इत्यनुवर्तते। नुगतो नुनासिकान्तस्य इत्यस्मात् अतो नुक् इति। गुणो यङ्लुकोः इत्यस्मात् यङ्लुकोरिति च। तदाह अनयोरित्यादि सूत्रार्थः द्रष्टव्यः। अनयोः अभ्यासस्य अतः नुक् स्यात्। यङ्लुकोः इदं कार्यम् अग्रे यङ्लुक् प्रकरणे अपि अस्माभिः स्मर्तव्यं। प्रकृते यङि परतः तु भवत्येव। मया पूर्वमुक्तं द्वित्वात् पूर्वम् इदं कार्यं न, तथा नास्ति, परिष्कुर्वन्तु। द्वित्वम् आदौ भवेत्, यतः द्वित्वानन्तरमेव खलु अभ्यासः लप्स्यते, वा न वा? अतः प्रकृते तत्र चर चर या अभ्यासकार्यमपि चर य ततः अयं नुक् भविष्यति। व्याख्याता कथयति नुकि ककारः इत्। अत्र यः ककारः वर्तते सः इत् संज्ञकः अस्ति। उकारः उच्चारणार्थः समीचीनं। नु इति अवशिष्यते, अतः चन् चर् या सम्यक्। ततः लक्ष्यं तु अस्माकं वर्तते चञ्चूर्यते इति साधनीयमस्ति। अत्र इतोपि कानिचन कार्याणि वक्ष्यन्ते इत्यस्ति। व्याख्याता अग्रे कथयति लक्ष्यते इति। मूले पश्यन्तु, नुक् इत्यनेन अनुस्वारो लक्ष्यते, एवं खलु? व्याख्याता कथयति नुगतो नुनासिकान्तस्य इति पूर्वसूत्रे यञ्यम्यते रम्यते इत्यादौ अनुस्वारश्रवणार्थं नुक् इति अनुस्वारोपलक्षणम् आश्रयणीयम् इति, एवं खलु? तद् नुगतो नुनासिकान्तस्य इति तु एतावता न पठितमस्ति, अग्रे पठ्येत, एवं खलु? तर्हि
अन्यथा झलपरकत्वाभावात् नश्चापदान्तस्य झलि इति अनुस्वारासम्भवात् नकारः एव श्रूयेत इत्युक्तं भाष्ये। एवं भाष्ये उक्तं वर्तते। अतः प्रकृते नुकाः अनुस्वारः लक्ष्यते इति कथयति। तस्य एव इह अनुवृत्तेः अत्रापि अनुस्वारोपलक्षणार्थत्वम् इति भावः। नाम प्रकृतेपि अस्य अनुस्वारोपलक्षणार्थत्वमेव स्वीक्रियते इति भावः। अपि च नुगतोऽनुनासिकान्तस्य सत्यम् इदं सूत्रम् अचिरेण अग्रे आगमिष्यति, पठिष्यते। भवतु नाम आम्। अग्रे कथयति पदान्तवदिति वार्तिकम् अस्ति। स च पदान्तवद्वाच्यः। सः कः? सः नुक् इति भावः। व्याख्याता कथयति नुगतोऽनुनासिकान्तस्य इति पूर्वसूत्रस्थमिदं वार्तिकम् अत्राप्यनुवर्तते इति भावः। तत्रैव वार्तिकमिदं पठ्यते भाष्ये। तस्य इहापि अनुवृत्तिः अस्ति, लक्ष्यानुरोधेन तन्निर्णीयते। तर्हि एतावता का स्थितिः आगता? चन् चर् य, चन् चर् य, नकारस्य अनुस्वारः नकारस्य नश्चापदान्तस्य झलि एवम् अनुस्वारः परसवर्णत्वेन ञकारः लभ्यते। अतः अनुस्वारयुक्ता स्थितिः चञ्चर् य, परसवर्णयुक्ता स्थितिः अनुस्वारस्य यै परसवर्णः वापदान्तस्य चञ्चर् य इति च अपरा स्थितिः। नाम द्विविधं रूपम् अत्र लप्स्यते। मूले उच्यते वापदान्तस्य इति यथा स्यात्। नाम यद्यपि पदान्तस्थः अयं नुक् नास्ति, पदान्तत्वम् अयं नुक् न भजते, एवं खलु। तथापि पदान्तवद्भावः अत्र क्रियते। स च पदान्तवत् वाच्यः। पदान्तवत्त्वम् अतिदिश्यते अत्र वापदान्तस्य इत्यस्य प्रवृत्त्यर्थं येन चञ्चूर्यते इति परसवर्णानुसारयुक्तं रूपद्वयं लभ्येत। अस्तु। अभ्यासोत्तरखण्डस्थः यः चकारात् परतः अकारः तस्य ऊकारः कथं वा लभ्येत? तदर्थम् अग्रे अनुशासनम् उपस्थाप्यमानं वर्तते। साप्तमिकं सूत्रम् अग्रिममेव भवति अष्टाध्याय्यामपि। उत्परस्यातः इति सूत्रे उत् इति एकं पदमस्ति, परस्य इति चापरं पदं वर्तते, अतः इति च अपरं पदं वर्तते, तृतीयम् अन्तिमं पदं वर्तते। उत् इति प्रथमान्तं भवति, परस्य इति षष्ठ्यन्तम् अस्ति, अतः इत्यपि षष्ठ्यन्तम् एव वर्तते। व्याख्याता कथयति अत्र लोपोऽभ्यासस्य इत्यस्मात् अभ्यासस्य इत्यनुवृत्तं परशब्दयोगात् पञ्चम्या विपरिणम्यते। गुणो यङ्लुकोः इत्यतः यङ्लुकोरिति चरफलोश्च इति च अनुवर्तते। चरफलोश्च इति तु साक्षात् गतसूत्रमेव अस्ति। तदाह चरफलोरित्यादि दीर्घ इति मूले आदौ चरफलोरित्यादि इति सूत्रार्थम् आदौ पश्यामः, दीर्घविचारं पश्चात् कुर्मः। कथयति चरफलोः अभ्यासात् परस्य अतः उत् स्यात् ञङ्लुकोः। अस्माकं सविधसा स्थितिः लब्धा एव वर्तते। चन् इति नुक् सहितः अभ्यासः वर्तते, ततः उत्तरखण्डस्य चर इत्येतस्य यः अकारः वर्तते तस्य स्थाने उदादेशः भवति। का स्थितिः जायते? चञ्चुर्या
ततः व्याख्याता कथयति दीर्घ इति उकारस्य इति शेषः मूले उक्तं खलु हलिच इति दीर्घः। इदं तु सूत्रम् अस्माभिः पूर्वं पठितमेव एवं खलु। चञ्चूर्या इति धातुः अत्र सिद्धो भवति। व्याख्याता कथयति गर्हितं चरचित्यर्थः। अग्रे च कथयति ञङिद्वित्वे हलादिशेषे अभ्यासादुपरि अनुस्वारागमे वा पदान्तस्य इति तस्य परसवर्णे ञकारे। एषा नाम साक्षात् अनुस्वारागममेव कथयति, नाम तदेव भाष्ये उक्तसिद्धान्तानुरूपम् अत्र अनुस्वारोपलक्षणार्थः एव नुक् इति। अस्तु, ञकारे उत्तरखण्डे अकारस्य उत्वेतस्य दीर्घः परसवर्णाभावपक्षेत्वाः चञ्चूर्यते इति। रूपाणि वदामः। अनुनासिकानुस्वारस्य उच्चारणे ईषदिव भेदः, अतः रूपाणि वयं सकृदेव वदिष्यामः। लटि चञ्चूर्यते, चञ्चूर्येते, चञ्चूर्यन्ते, चञ्चूर्यसे, चञ्चूर्येथे, चञ्चूर्यध्वे, चञ्चूर्ये, चञ्चूर्यावहे, चञ्चूर्यामहे। लिटि तत्रापि कृञिलिटि, कृञिलिटि। चञ्चूराञ्चक्रे अत्रापि यस्य हलः इत्यादिकं स्मर्तव्यं। चञ्चूराञ्चक्रे, चञ्चूराञ्चक्राते, चञ्चूराञ्चक्रिरे, चञ्चूराञ्चकृषे, चञ्चूराञ्चक्राथे, चञ्चूराञ्चकृध्वे, चञ्चूराञ्चक्रे, चञ्चूराञ्चकृवहे, चञ्चूराञ्चकृमहे। भुवि लिटि चञ्चूरां बभूव, चञ्चूरां बभूवतुः, चञ्चूरां बभूवुः, चञ्चूरां बभूविध, चञ्चूरां बभूवधुः, चञ्चूरां बभूव, चञ्चूरां बभूव, चञ्चूरां बभूविव, चञ्चूरां बभूविम। असि लिटि चञ्चूरामासा, चञ्चूरामासतुः, चञ्चूरामासुः, चञ्चूरामासिथ, चञ्चूरामासथुः, चञ्चूरामासा, चञ्चूरामासा, चञ्चूरामासिव, चञ्चूरामासिम। डुटि चञ्चूरिता, चञ्चूरितारौ, चञ्चूरितारः, चञ्चूरितासे, चञ्चूरितासाथे, चञ्चूरिताध्वे, चञ्चूरिताहे, चञ्चूरितास्वहे, चञ्चूरितास्महे। लृटि चञ्चूरिष्यते, चञ्चूरिष्येते, चञ्चूरिष्यन्ते, चञ्चूरिष्यसे, चञ्चूरिष्येथे, चञ्चूरिष्यध्वे, चञ्चूरिष्ये, चञ्चूरिष्यावहे, चञ्चूरिष्यामहे। लोटि चञ्चूर्यतां, चञ्चूर्येतां, चञ्चूर्यन्तां, चञ्चूर्यस्व, चञ्चूर्येथां, चञ्चूर्यध्वं, चञ्चूर्यै, चञ्चूर्यावहै, चञ्चूर्यामहै। लङि अचञ्चूर्यता, अचञ्चूर्येताम्, अचञ्चूर्यन्ता, अचञ्चूर्यथाः, अचञ्चूर्येथाम्, अचञ्चूर्यध्वम्, अचञ्चूर्ये, अचञ्चूर्यावहि, अचञ्चूर्यामहि। विधिलिङि चञ्चूर्येता, चञ्चूर्येयातां, चञ्चूर्येरन्, चञ्चूर्येथाः, चञ्चूर्येयाथां, चञ्चूर्येध्वम्, चञ्चूर्येय, चञ्चूर्येवहि, चञ्चूर्येमहि। आश्रिलिङि चञ्चूरिशीष्ठ, चञ्चूरिशीयास्तां, चञ्चूरिशीरन्, चञ्चूरिशीष्ठाः, चञ्चूरिशीयास्थां, चञ्चूरिशीध्वम्, चञ्चूरिशीय, चञ्चूरिशीवहि, चञ्चूरिशीमहि। ततः लुङि तत्र अचञ्चूरिष्ट, अचञ्चूरिषाताम्, अचञ्चूरिषत, अचञ्चूरिष्ठाः, अचञ्चूरिषाथाम्, अचञ्चूरिध्वम्, अचञ्चूरिषि, अचञ्चूरिष्वहि, अचञ्चूरिष्महि। ततः लृङि अचञ्चूरिष्यत, अचञ्चूरिष्येताम्, अचञ्चूरिष्यन्त, अचञ्चूरिष्यथाः, अचञ्चूरिष्येथाम्, अचञ्चूरिष्यध्वम्, अचञ्चूरिष्ये, अचञ्चूरिष्यावहि, अचञ्चूरिष्यामहि। इति इमानि अत्र रूपाणि भवन्ति। अग्रे यद्यपि सूत्रे फलधातुः नास्ति, नाम लुपसदचरजप इत्यादि सूत्रे, परन्तु चरफलोश्च इत्यत्र अस्ति, अतः तस्यापि रूपं दत्तं वर्तते। अयं फलनिष्पत्तौ
इति धातुः अथवा ञफलाविसरणे इति वा धातुः अत्र गृहीतुं शक्यः। तत्र पंफुल्यते व्याख्याता कथयति अत्र अनुस्वारस्य मकारः परसवर्णः नाम तदेव फल यङ् फल्फल यङ् फफल यङ् अभ्यासचर्चा पफल यङ् नुगागमः पन्फल यङ् अनुस्वारः परसवर्णं पङ् फल उत्परस्यातः पंफुल हलिच पंफूल नैव हलिच अत्र न प्रवर्तते वा रोरुपधायाः इत्यपि तत्र अपेक्षितं खलु आमां तथा अत्र नास्ति अतः अत्र हलिच इत्यस्य निमित्ताभावात् प्रवृत्तिरेव नास्ति अतः ह्रस्वः उकारः एव। तर्हि पंफुल्या इति धातुः अत्र भवति। वयमत्र सकृदेव रूपाणि वदिष्यामः यतः मकारस्य अनुसारस्य च प्रकृते संहितायाम् उच्चारणे तावान् अधिकः भेदः न भवति। लटि पंफुल्यते पंफुल्येते पंफुल्यन्ते पंफुल्यसे पंफुल्येथे पंफुल्यध्वे पंफुल्ये पंफुल्यावहे पंफुल्यामहे। ततः लिटि पंफुलाञ्चक्रे पंफुलाञ्चक्राते पंफुलाञ्चक्रिरे पंफुलाञ्चक्रिषे पंफुलाञ्चक्राते पंफुलाञ्चक्रिड्वे पंफुलाञ्चक्रे पंफुलाञ्चक्रिवहे पंफुलाञ्चक्रिमहे यस्य हलः इत्यादिकं समर्थव्यं। भुवि लिटि पंफुलां बभूव पंफुलां बभूवतुः पंफुलां बभूवुः पंफुलां बभूविथ पंफुलां बभूवथुः पंफुलां बभूव पंफुलां बभूव पंफुलां बभूविव पंफुलां बभूविम। असिलिटि पंफुलामासा पंफुलामासतुः पंफुलामासुः पंफुलामासिथ पंफुलामासथुः पंफुलामासा पंफुलामासा पंफुलामासिव पंफुलामासिम। लुटि पंफुलिता पंफुलितारौ पंफुलितारः पंफुलितासे पंफुलितासाथे पंफुलिताध्वे पंफुलिताहे पंफुलितास्वहे पंफुलितास्महे। लृटि पंफुलिष्यते पंफुलिष्येते पंफुलिष्यन्ते पंफुलिष्यसे पंफुलिष्येथे पंफुलिष्यध्वे पंफुलिष्ये पंफुलिष्यावहे पंफुलिष्यामहे। लोटि पंफुल्यतां पंफुल्येतां पंफुल्यन्तां पंफुल्यस्व पंफुल्येथां पंफुल्यध्वं पंफुल्यै पंफुल्यावहै पंफुल्यामहै। लङि अपंफुल्यता अपंफुल्येताम् अपंफुल्यन्ता अपंफुल्यथाः अपंफुल्येथाम् अपंफुल्यध्वम् अपंफुल्ये अपंफुल्यावहि अपंफुल्यामहि। ततः विधिलिङि पंफुल्येता पंफुल्येयातां पंफुल्येरन् पंफुल्येथाः पंफुल्येयाथां पंफुल्येध्वं पंफुल्येय पंफुल्येवहि पंफुल्येमहि। आश्रितलिङि पंफुलिशीष्ट पंफुलिशीयास्तां पंफुलिशीरन् पंफुलिशीष्ठाः पंफुलिशीयास्थां पंफुलिशीध्वं पंफुलिशीय पंफुलिशीवहि पंफुलिशीमहि। लुङि अपंफुलिष्ट अपंफुलिशाताम् अपंफुलिशता अपंफुलिष्ठाः अपंफुलिशाथाम् अपंफुलिध्वम् अपंफुलिशि अपंफुलिष्वहि अपंफुलिष्महि। लृङ् लकारे अपंफुलिष्यता अपंफुलिष्येताम् अपंफुलिष्यन्ता अपंफुलिष्यथाः अपंफुलिष्येथाम् अपंफुलिष्यध्वम् अपंफुलिष्ये अपंफुलिष्यावहि अपंफुलिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। इदानीं पुनः तत्रैव गच्छामः। लुप सद चार अग्रे धातुः अस्ति जप
तदनन्तरं जभ, तदनन्तरं दः, तदनन्तरं दश, एवं खलु। एतेषां सर्वेषामपि धातूनाम् अभ्यासस्य नुगागमः अग्रिम अनुशासनेन अथवा सूत्रेण उच्यमानः वर्तते। तत्र गृ एकः धातुः अवशिष्यते, अन्ये जपधातोः आरभ्य अग्रिमसूत्रे परिगणिताः दृश्यन्ते। भञ्जपश इति धातुद्वयम् अतिरिक्तमपि दृश्यते। अस्तु, सूत्रं पठामः। प्रसङ्गः वर्तते जपधातोः। तत्र सूत्रम् एवं वर्तते अग्रे नुगागमविधायकं जापाजाभदः दशभञ्जपशाञ्च इति। जापाजाभदः दशभञ्जपशां षष्ठीविभक्तेः बहुवचनान्तम् इदं रूपं भवति, च इति अव्ययं भवति। जापाजाभदः दशभञ्जपश एतेषाम् इतरेतरयोगद्वन्द्वः अत्र भवति। व्याख्याता कथयति चरफलोश्च इत्यत्र यदनुवृत्तं तत्सर्वम् इहाप्यनुवर्तते। तत्र किं किम् अनुवृत्तम्? अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य, नुक्तोऽनुनासिकान्तस्य इत्यतः अतः नुक् इति च गुणो यङ्लुकोः इत्यस्मात् यङ्लुकोः इति तत्तत्सर्वम् अत्रापि अनुवर्तते। तदाह येषाम् इति सूत्रार्थः अवलोक्यताम्। येषाम् अभ्यासस्य नुक् स्यात् यङ्लुकोः, यङि यङ्लुकि च, एवं खलु। तत्र उदाह्रियते गर्हितं जपति जञ्जप्यते इत्यादि, एवं खलु। इत्यादि व्याख्याता कथयति इत्यादि इत्यादि इति जञ्जभ्यते, दन्दह्यते, दन्दश्यते, बम्भज्यते, पम्पश्यते। पश धात्वन्तं सर्वाणि अपि रूपाणि उक्तवान्। वयं तु मूले प्रदत्तस्य तत्र क्रियापदस्य एव रूपाणि तत्र कथयामः। अन्येषां रूपाणि तु पूर्ववदेव ज्ञेयानि। आम्, सूत्रे पठितस्यापि रूपाणि वदिष्यामः। यः धातुः सूत्रे अपि पठितः वर्तते तस्यापि रूपाणि वयं वदन्तः एव स्मः सर्वे आरम्भादेव, अतः अत्रापि वदामः। यत्र एतावत् साधितं तर्हि अग्रे किमर्थं त्यजामः, अवश्यं वदामः। स्यान्नाम तत्र समानता वा रूपेषु। अस्तु, तर्हि जप धातुं स्वीकृत्य यङ् प्रत्ययः विधीयते। यङ् प्रत्ययं कुर्मः। जप यङ्, जप जप यङ्, ज जप यङ्, नुक् जञ्जप यङ्, परसवर्णः जञ्जप यङ्, जञ्जप्या, एवं खलु। लटी रूपाणि वदामः। जञ्जप्यते, जञ्जप्येते, जञ्जप्यन्ते, जञ्जप्यसे, जञ्जप्येथे, जञ्जप्यध्वे, जञ्जप्ये, जञ्जप्यावहे, जञ्जप्यामहे। लिटि तत्रापि क्री लिटि। जञ्जप्याञ्चक्रे, जञ्जप्याञ्चक्राते, यस्य हलः इति स्मर्तव्यम्। अतः यशब्दलोपे सति जञ्जपाञ्चक्रे, जञ्जपाञ्चक्राते, जञ्जपाञ्चक्रिरे, जञ्जपाञ्चक्रिषे, जञ्जपाञ्चक्राते, जञ्जपाञ्चक्रिड्वे, जञ्जपाञ्चक्रे, जञ्जपाञ्चक्रिवहे, जञ्जपाञ्चक्रिमहे। भुविलिटि जञ्जपां बभूव, जञ्जपां बभूवतुः, जञ्जपां बभूवुः, जञ्जपां बभूविथ, जञ्जपां बभूवथुः, जञ्जपां बभूव, जञ्जपां बभूव, जञ्जपां बभूविव, जञ्जपां बभूविम। असिरिटि जञ्जपामास, जञ्जपामासतुः, जञ्जपामासुः, जञ्जपामासिथ, जञ्जपामासथुः, जञ्जपामास, जञ्जपामास, जञ्जपामासिव, जञ्जपामासिम। लुटि जञ्जपिता, जञ्जपितारौ, जञ्जपितारः,
जंजपिता से जंजपिता साथ है जंजपिता द्वे, जंजपिता है जंजपिता स्व है जंजपिता स्म है। ततः लृटि जंजपिष्यते जंजपिष्येते जंजपिष्यन्ते जंजपिष्यसे जंजपिष्येथे जंजपिष्यद्वे, जंजपिष्ये जंजपिष्यावहे जंजपिष्यामहे। ततः अग्रे लोटि जंजप्यतां जंजप्येतां जंजप्यन्तां जंजप्यस्व जंजप्येतां जंजप्यध्वं, जंजप्यै जंजप्यावहै जंजप्यामहै। लङि अजंजप्यता अजंजप्येताम् अजंजप्यन्तम् अजंजप्यन्ता अजंजप्यथाः अजंजप्येथाम् अजंजप्यध्वम्, अजंजप्ये अजंजप्यावहि अजंजप्यामहि। विधिलिङ्गि जंजप्येता जंजप्येयातां जंजप्येरन्, जंजप्येथाः जंजप्येयाथां जंजप्येध्वम्, जंजप्येया जंजप्येवहि जंजप्येमहि। आशीर्लिङ्गि जंजपिशीष्ट जंजपिशीयास्तां जंजपिशीरन्, जंजपिशीष्ठाः जंजपिशीयास्थां जंजपिशीध्वम्, जंजपिशीय जंजपिशीवहि जंजपिशीमहि। लुङि अजंजपिष्टा अजंजपिष्टा अजंजपिषाताम् अजंजपिषता, अजंजपिष्ठाः अजंजपिषाथाम् अजंजपिध्वम्, अजंजपिषि अजंजपिष्वहि अजंजपिष्महि। लृङि अजंजपिष्यता अजंजपिष्येताम् अजंजपिष्यन्ता, अजंजपिष्यथाः अजंजपिष्येथाम् अजंजपिष्यध्वम्, अजंजपिष्ये अजंजपिष्यावहि अजंजपिष्यामहि। ततः जभधातोः जंजभ्यते इति भवति। तस्य लटि जंजभ्यते जंजभ्येते जंजभ्यन्ते जंजभ्यसे जंजभ्येते जंजभ्यध्वे, जंजभ्ये जंजभ्यावहे जंजभ्यामहे। लिटि जंजभान् चक्रे जंजभान् चक्राते जंजभान् चक्रिरे, जंजभान् चक्रिषे जंजभान् चक्राथे जंजभान् चक्रिड्वे, जंजभान् चक्रे जंजभान् चक्रिवहे जंजभान् चक्रिमहे। भूलिटि जंजभां बभूव जंजभां बभूवतुः जंजभां बभूवुः, जंजभां बभूविथ जंजभां बभूवथुः जंजभां बभूव, जंजभां बभूव जंजभां बभूविव जंजभां बभूविम। असिलिटि जंजभामासा जंजभामासतुः जंजभामासुः, जंजभामासिथ जंजभामासथुः जंजभामासुः, जंजभामासा जंजभामासिव जंजभामासिम। लुटि जंजभिता जंजभितारौ जंजभितारः, जंजभितासे जंजभितासाथे जंजभिताध्वे, जंजभिताहे जंजभितास्वहे जंजभितास्महे। लृटि जंजभिष्यते जंजभिष्येते जंजभिष्यन्ते, जंजभिष्यसे जंजभिष्येथे जंजभिष्यध्वे, जंजभिष्ये जंजभिष्यावहे जंजभिष्यामहे। लोटि जंजभ्यतां जंजभ्येतां जंजभ्यन्तां, जंजभ्यस्व जंजभ्येतां जंजभ्यध्वम्, जंजभ्यै जंजभ्यावहै जंजभ्यामहै। लङि अजंजभ्यता अजंजभ्येताम् अजंजभ्यन्ता, अजंजभ्यथाः अजंजभ्येताम् अजंजभ्यध्वम्, अजंजभ्ये अजंजभ्यावहि अजंजभ्यामहि। विधिलिङि जंजभ्येता जंजभ्येयातां जंजभ्येरन्, जंजभ्येथाः जंजभ्येयाथां जंजभ्येध्वम्, जंजभ्येया जंजभ्येवहि जंजभ्येमहि। लुङि जंजभिषीष्ट जंजभिषीयास्तां जंजभिषीरन्, जंजभिषीष्ठाः जंजभिषीयास्थां जंजभिषीध्वम्, जंजभिषीय जंजभिषीवहि जंजभिषीमहि। इति आशीर्लिङ्गे सम्पन्नानि न तु लुङि क्षन्तव्यः। अधुना लुङि अजंजभिष्टा अजंजभिषाताम् अजंजभिषता,
अजञ्जभिष्ठाः अजञ्जभिषाथाम् अजञ्जभिष्ठुम् अजञ्जभिषि अजञ्जभिष्वहि अजञ्जभिष्महि लृङि अजञ्जभिष्यता अजञ्जभिष्येताम् अजञ्जभिष्यन्ता अजञ्जभिष्यथाः अजञ्जभिष्येथाम् अजञ्जभिष्यध्वम् अजञ्जभिष्ये अजञ्जभिष्यावहि अजञ्जभिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे दः धातुः अस्ति, नाम यङ् विधायके सूत्रे अपि तत्र कृते नुग् विधायके सूत्रे अपि, अतः तत्र दन्दह्यते इति रूपं भवति। लटि दन्दह्यते दन्दह्येते दन्दह्यन्ते दन्दह्यसे दन्दह्येथे दन्दह्यत्थे दन्दह्ये दन्दह्यावहे दन्दह्यामहे लिटि तत्रापि क्रीडिटि दन्दहान् चक्रे दन्दहान् चक्राते दन्दहान् चक्रिरे दन्दहान् चक्रिषे दन्दहान् चक्राथे दन्दहान् चक्रिड्वे दन्दहान् चक्रे दन्दहान् चक्रिवहे दन्दहान् चक्रिमहे भुविरिटि दन्दहां बभूव दन्दहां बभूवतुः दन्दहां बभूवुः दन्दहां बभूविथ दन्दहां बभूवथुः दन्दहां बभूव दन्दहां बभूव दन्दहां बभूविव दन्दहां बभूविम असिरिटि दन्दहामासा दन्दहामासतुः दन्दहामासुः दन्दहामासिथ दन्दहामासथुः दन्दहामासा दन्दहामासा दन्दहामासिव दन्दहामासिम लुटि दन्दहिता दन्दहितारौ दन्दहितारः दन्दहितासे दन्दहितासाथे दन्दहिताध्वे दन्दहिताहे दन्दहितास्वहे दन्दहितास्महे लृटि दन्दहिष्यते दन्दहिष्येते दन्दहिष्यन्ते दन्दहिष्यसे दन्दहिष्येथे दन्दहिष्यध्वे दन्दहिष्ये दन्दहिष्यावहे दन्दहिष्यामहे लोटि दन्दह्यतां दन्दह्येतां दन्दह्यन्तां दन्दह्यस्व दन्दह्येथां दन्दह्यध्वं दन्दह्यै दन्दह्यावहै दन्दह्यामहै लङि अदन्दह्यता अदन्दह्येताम् अदन्दह्यन्ता अदन्दह्यथाः अदन्दह्येथाम् अदन्दह्यध्वम् अदन्दह्ये अदन्दह्यावहि अदन्दह्यामहि विधिलिङि दन्दह्येता दन्दह्येयातां दन्दह्येरन् दन्दह्येथाः दन्दह्येयाथां दन्दह्येध्वम् दन्दह्येय दन्दह्येवहि दन्दह्येमहि आशिलिङि दन्दहिशीष्ट दन्दहिषीयास्तां दन्दहिषीरन् दन्दहिशीष्ठाः दन्दहिषीयास्थां दन्दहिषीध्वम् दन्दहिषीय दन्दहिषीवहि दन्दहिषीमहि लुङि अदन्दहिष्ट अदन्दहिष्ट अदन्दहिषाताम् अदन्दहिषता अदन्दहिष्ठाः अदन्दहिषाथाम् अदन्दहिध्वम् अदन्दहिषि अदन्दहिष्वहि अदन्दहिष्महि लृङि अदन्दहिष्यता अदन्दहिष्येताम् अदन्दहिष्यन्ता अदन्दहिष्येथाः अदन्दहिष्येथाम् अदन्दहिष्यध्वम् अदन्दहिष्ये अदन्दहिष्यावहि अदन्दहिष्यामहि दशधातुः अग्रिमः वर्तते। दशि भाषार्थः चुरादिषु पठितः। तत्र सर्वत्रापि गर्हितार्थः न विस्मर्तव्यः, यतोहि गर्हायाम् इत्युक्तं, भावगर्हायाम् इत्युक्तं लुपसदचर इत्यादि सूत्रे। प्रकृतसूत्रे अपि अग्रिमः दश इत्येव धातुः वर्तते, अतः जपजप दशदहान् जप जपः दह दश भञ्जपठाञ्च इत्यनेन नुक्। तत्र बम्भज्य इति भवति यत्र यङन्तः धातुः। अस्य लटि बम्भज्यते बम्भज्येते बम्भज्यन्ते बम्भज्यसे बम्भज्येथे बम्भज्यध्वे बम्भज्ये बम्भज्यावहे बम्भज्यामहे लिटि
बंभजाञ्चक्रे बंभजाञ्चक्राते बंभजाञ्चक्रिरे बंभजाञ्चक्रिषे बंभजाञ्चक्राते बंभजाञ्चक्रिढ्वे बंभजाञ्चक्रे बंभजाञ्चक्रिवहे बंभजाञ्चक्रिमहे। भुविरिटि बंभजां बभूव बंभजां बभूवतुः बंभजां बभूवुः बंभजां बभूविथ बंभजां बभूवथुः बंभजां बभूव बंभजां बभूव बंभजां बभूविव बंभजां बभूविम। असिरिटि बंभजामासा बंभजामासतुः बंभजामासुः बंभजामासिथ बंभजामासथुः बंभजामासा बंभजामासा बंभजामासिव बंभजामासिम। लुटि बंभजिता बंभजितारौ बंभजितारः बंभजितासे बंभजितासाथे बंभजिताध्वे बंभजिताहे बंभजितास्वहे बंभजितास्महे। लृटि बंभजिष्यते बंभजिष्येते बंभजिष्यन्ते बंभजिष्यसे बंभजिष्येथे बंभजिष्यध्वे बंभजिष्ये बंभजिष्यावहे बंभजिष्यामहे। लोटि बंभज्यतां बंभज्येतां बंभज्यन्तां बंभज्यस्व बंभज्येथां बंभज्यध्वं बंभज्यै बंभज्यावहै बंभज्यामहै। लङि अबंभज्यता अबंभज्येताम् अबंभज्यन्ता अबंभज्यथाः अबंभज्येथाम् अबंभज्यध्वम् अबंभज्ये अबंभज्यावहि अबंभज्यामहि। विधिलिङि बंभज्येता बंभज्येयातां बंभज्येरन् बंभज्येथाः बंभज्येयाथां बंभज्येध्वं बंभज्येया बंभज्येवहि बंभज्येमहि। आशीर्लिङि बंभजिषीष्ठ बंभजिषीयास्तां बंभजिषीरन् बंभजिषीष्ठाः बंभजिषीयास्थां बंभजिषीध्वं बंभजिषीया बंभजिषीवहि बंभजिषीमहि। लुङि अबंभजिष्ठा अबंभजिषाताम् अबंभजिषता अबंभजिष्ठाः अबंभजिषाथाम् अबंभजिध्वम् अबंभजिषि अबंभजिष्वहि अबंभजिष्महि। आशीर्लिङि क्षन्तव्ये लृङि लुङि सम्पन्नानि अधुनानि लुङि सम्पन्नानि अधुना लृङि वदामः। अबंभजिष्यत अबंभजिष्येताम् अबंभजिष्यन्त अबंभजिष्यथाः अबंभजिष्येथाम् अबंभजिष्यध्वम् अबंभजिष्ये अबंभजिष्यावहि अबंभजिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे भञ्ज जप जभ दाह दश भञ्ज अग्रे पश धातुः भवति नुग् विधायके सूत्रे, न तु लुपसदचर। तत्र तु गृ धातुः इति अवशिष्टः वर्तते, तत्रत्यः विशेषस्तु अग्रे वक्ष्यते अचिरेण। क्षन्तव्यः पशधातोः नुकि सति यङन्तः धातुः भवति पम्पश्या इति। अत्र तु गर्हार्थः नास्ति, यतोहि सूत्रे नाम लुपसदचरजप इत्यादि सूत्रे अयं धातुः न पठितः, अतः पुनः पुनः अतिशयेन वा पाशयति। चुरादिगणे अयं धातुः पठितः। अतः पम्पश्य इति यङन्तस्य धातोः लटिरूपाणि वदामः। पम्पश्यते पम्पश्येते पम्पश्यन्ते पम्पश्यसे पम्पश्येथे पम्पश्यध्वे पम्पश्ये पम्पश्यावहे पम्पश्यामहे। लिटि पम्पशाञ्चक्रे पम्पशाञ्चक्राते पम्पशाञ्चक्रिरे पम्पशाञ्चक्रिषे पम्पशाञ्चक्राथे पम्पशाञ्चक्रिढ्वे पम्पशाञ्चक्रे पम्पशाञ्चक्रिवहे पम्पशाञ्चक्रिमहे। भुविलिटि पम्पशां बभूव पम्पशां बभूवतुः पम्पशां बभूवुः पम्पशां बभूविथ पम्पशां बभूवथुः पम्पशां बभूव पम्पशां बभूव पम्पशां बभूविव पम्पशां बभूविम। असिरिटि पम्पशामास पम्पशामासतुः पम्पशामासुः पम्पशामासिथ पम्पशामासथुः पम्पशामासा पम्पशामास पम्पशामासिव पम्पशामासिम। लुटि
पंपशिता पंपशितारौ पंपशितारः पंपशितासे पंपशितासाथे पंपशिताध्वे पंपशिताहे पंपशितास्वहे पंपशितास्महे। लृटि पंपशिष्यते पंपशिष्येते पंपशिष्यन्ते पंपशिष्यसे पंपशिष्येथे पंपशिष्यध्वे पंपशिष्ये पंपशिष्यावहे पंपशिष्यामहे। लोटि लृटि युक्तानि अधुना लोटि पंपश्यतां पंपश्येतां पंपश्यन्तां पंपश्यस्व पंपश्येथां पंपश्यध्वं पंपश्यै पंपश्यावहै पंपश्यामहै। लङि अपंपश्यता अपंपश्येताम् अपंपश्यन्ताम् अपंपश्यस्व अपंपश्येथाम् अपंपश्यध्वम् अपंपश्ये अपंपश्यावहि अपंपश्यामहि। विधिनिङ् लकारे पंपश्येता पंपश्येयातां पंपश्येरन् पंपश्येथाः पंपश्येयाथां पंपश्येध्वं पंपश्येया पंपश्येवहि पंपश्येमहि। आशीर्लिङ्गि पंपिषि श्रीष्ट पंपिषि श्रियास्तां पंपिषि श्रीरन् पंपिषि श्रीष्ठाः पंपिषि श्रियास्थां पंपिषि श्रीध्वं पंपिषि श्रीय पंपिषि श्रीवहि पंपिषि श्रीमहि। लुङि अपंपशिष्ट अपंपशिषाताम् अपंपशिषता अपंपशिष्ठाः अपंपशिषाथाम् अपंपशिध्वम् अपंपशिषि अपंपशिष्वहि अपंपशिष्महि। ततः लृङि अपंपशिष्यत अपंपशिष्येताम् अपंपशिष्यन्ताम् अपंपशिष्यथाः अपंपशिष्येथाम् अपंपशिष्यध्वम् अपंपशिष्ये अपंपशिष्यावहि अपंपशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। आम् मूले इत्यादि इत्युक्त्वा तदनन्तरं गृ इति धातोः सन्दर्भे एव उच्यमानं वर्तते। व्याख्याता किञ्चित् अग्रे कथयन् अस्ति। किं कथयति चेत् पसधातुर्दन्त्यान्तः सौत्रः गत्यर्थः इति माधवः तालव्यान्तः इति काशिका। पस इत्यपि कश्चन धातुः वर्तते। तथा चेत् तर्हि तु तत्र पंपस्यते पंपस्येते पंपस्यन्ते इत्यादीनि रूपाणि भविष्यन्ति, परन्तु मूले अस्य चर्चा नास्ति, अतः अस्य रूपाणि न अस्माभिः उच्यन्ते। व्याख्यात्र अयं विचारः उच्यमानः वर्तते। इदानीं मित्राणि लुपसदचरजपज्जबः दः दश गुरुभ्यो भावग्रहायाम् इति धातौ इति सूत्रे अन्तिमं धातुं वयं पठामः अधुना। गृ इति गृ निगरणे इति धातुः पूर्वं पठितः। गिरति गिलति इत्यादीनि तस्य रूपाणि अस्माभिः साधितानि वयं जानीमः, सुपरिचितः अयं धातुः अस्माकं। तत्र कश्चन विशेषः उच्यमानः वर्तते। तदर्थमग्रे सूत्रमेव ग्रन्थकारेण पठ्यमानं वर्तते। सूत्रं वर्तते ग्रोयङि इति। सूत्रे ग्रह इति प्रथमं पदं वर्तते। इदं षष्ठीविभक्तेः एकवचनान्तं भवति। ञङि इति सप्तमी विभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति गृ इत्यस्य ग्रह इति षष्ठ्ये एकवचनं कृपोरोलः इत्यतः रः लः इत्यनुवर्तते तदाह गिरतेरित्यादि। मूले सूत्रार्थः अस्ति। तं सूत्रार्थं वयम् अग्रिमे पाठे पठिष्यामः। कश्च अत्र विशेषः अस्ति, कथं गृ धातोः अत्र रूपाणि अग्रे सिद्ध्यन्ति, तानि रूपाणि च वयम् अग्रिमे पाठे एव पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च अस्माकं क्रमे क्षन्तव्यः तिङन्ते यङ् प्रकरणस्यास्य तृतीयः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।